ॐ नमो भगवते वासुदेवाय। चतुर्थस्कन्धः अथ प्रथमोऽध्यायः। मैत्रेय उवाच मनोस्तु शतरूपायां तिस्रकन्याश्च जज्ञिरे आकूतिर्देवहूतिश्च प्रसूतिरिति विश्रुताः आकूतिं रुचये प्रादाद् अभिभ्रातृमतिं नृपः पुत्रिका धर्ममाश्रित्य शतरूपानुमोदितः प्रजापतिः स भगवान् रुजिस्तस्यामजीजनत् मिथुनं ब्रह्मवर्चस्वी परमेण समाधिना यस्तयो पुरुषः साक्षात् विष्णुर्यञ्जज्ञस्वरूपधृक् या स्त्री सा दक्षिणा भूदेर्ंशभूदानपायिनी आनिन्ये स्वगृहं पुत्र्याः पुत्रं विततरोचिषम् स्वायम्भुवो मुदा युक्तो रुजिर्जग्राह दक्षिणां तां कामयानां भगवान् अनुवाहय्यजुषां पतिः तुष्टायां तोषमापन्न अजनयद्वादशात्मजान् तोषप्रतोष सन्दोषो भद्रशान्तिरिडस्पतिः इद्मकर्विर्विभुस्वह्नः सुदेवो रोचनोद्वशित् तुषिता नाम ते देवा आसन् स्वायम्भुवान्दरे मरीचिं मिश्रा ऋषयो यज्ञः सुरगणेश्वरः प्रियव्रतोतानपादौ मनुपुत्रौ महौजसौ तत्पुत्रपौत्रनपृन्नाम् अनुवर्वृत्तं तदन्तरं देवहूतिमदाताद कर्दमायात्मजा मनुः तल्सम्बन्धि श्रुतप्रायं भवदागददो मम दक्षाय ब्रह्मपुत्राय प्रसूतिं भगवान् मनुः प्रायच्छद्यत्कृतः सर्ग त्रिलोक्यां विततो महान् या कर्दमः सुधा प्रोक्ता नवब्रह्मर्षि पत्नयः तासां प्रसूति प्रसवं प्रोच्यमानं निबोध मे पत्नी मरीचेस्तु कला सुषुवे कर्दमात्मजां कश्यपं पूर्णिमानं च ययोरापूरितं जगत् पूर्णिमासुतविरजं विश्वगं च परन्दप देवकुल्यां हरे पाद शौचाद्या भूस्तरिद्दिवः अत्रे पत्न्यनसूयात्रीन् जज्ञे सूयशसुतान् दत्तं दुर्वाससं सोमम् आत्मेश ब्रह्म सम्भवान् विदुर उवाच अत्रे गृहे सुरश्रेष्ठाः स्थित्युत्पत्त्यन्धके तवः किञ्चित् चिकीर्षवो जाता एतदाख्याहि मे गुरो मैत्रेय उवाच ब्रह्मणानोदितः स्रष्टा इतिर्ब्रह्मविदाम्बरः सह पत्न्या यया वृक्षं कुलाद्रिं तपसि स्थितः तस्मिन् प्रसूनस्तवग पलाशाशोककानने वार्भिः स्रवद्भिरुद्धुर्खेष्टे निर्विन्द्याया समन्ददः प्राणायामेन संयम्य मनोवर्षशतं मुनिः अधिष्ठदेकपादेन निर्द्वन्द्वो निलभोजनः शरणं तं प्रपदेह्यं य एव जगदीश्वरः प्रजामात्मसमां मह्यं प्रयच्छत्विति चिन्तयन् तप्यमानां त्रिभुवनं प्राणायामैदसाग्निनां निर्गतेन मुनेर्मूर्ध नमस्सीक्ष्य प्रभवस्त्रयः आपःसरो मुनिगन्धर्व सिद्धविद्याधरो रगैः विधायमान यशस्सस्त दाश्रमपदं ययुः तत्प्रादुर्भावसंयोग विद्योतिदमना मुनिः उत्तिष्ठन्नेकपादेन ददर्श विबुदर्शभान् प्रणम्य दण्डवद्भूमा वुपदस्तेर्हणाञ्जलिः वृषहंसः सुपर्णस्तान् स्वै स्वैश्चिच्छिन्निदान् कृपावलोकेन हसद धनेनोपलम्बिदान् तद्रोचिषा प्रतिहते निमील्यं मुनिरक्षिणी चेदस्तदत्प्रवणं युञ्जन्नस्तावीत् संहताञ्जलिः श्लष्णया सुक्तया वाजा सर्वलोकगरीयसः अत्रिरुवाच
विश्वोद्भवस्थितिलयेषु विभज्यमानैर्मायागुणैरनुयुगं विगृहीतदेहाः ते ब्रह्म विष्णुगिरिशा प्रणतोऽस्म्यहं व तेभ्यः क एव भवदाम इहोपहूतकम् एको मयेक भगवान् विबुधप्रधानै चित्तीकृतप्रजननाय कथं न्यूयूयम् अत्रागतास्तनुभृदां मनसोऽपि दूराः भ्रूतप्रसीदद महानिह विस्मयो मे मैत्रेय उवाच इति तस्य वचः श्रुत्वा त्रयस्ते विबुधर्षभाः प्रत्याहुश्लक्षणावाच प्रहस्य तमृशं विभो देवा ऊचुः यदा कृतस्ते सङ्कल्पो भाव्यं तेनैव नान्यथा सत्सङ्कल्पस्य ते ब्रह्मन् यद्वैद्यायदि ते वयम् अदास्मद्दंशभूतास्ते आत्मजालोकविश्रुताः भविता रोगभद्रं ते विस्रप्स्यन्ति च ते यशः एवं कामवरं दत्त्वा प्रदिजग्मुसुरेश्वराः सभाजिदास्तयो सम्मृग् दम्पत्योर्मिषतोस्तदः सोमो भूद्ब्रह्मणोंशेन दत्तो विष्णोस्तु योगवित् दुर्वासा शङ्करस्यांशो निबाधागरिसप्रजाः श्रद्धा त्वगिरसपत्नी चतस्रो सुतकन्यकाः सीनीबाली कुकूराः चतुर्थ्यनुमदिस्तदा तल्पुत्रापवरावास्तां ख्यात्यौ सारोचिषेन्दरे उदत्यो भगवान् साक्षात् ब्रह्मिष्टश्च बृहस्पतिः पुलस्त्यो जनयन् पत्न्याम् अगस्त्यं च हविर्भुवि सोऽन्यजन्मनि दह्रागिर्विश्रवाश्च महातपाः तस्य यक्षपतिर्देवः कुबेरस्त्विडविडासुतः रावणः कुम्भकर्णश्च तदान्यस्यां विभीषणः पुलहस्य गतिर्भार्या त्रिनयः सूदसधी सुतान् कर्मश्रेष्ठं वरीयांसं सहिष्णुं च महामते क्रदोरभिक्रिया भार्या बालकिल्या न सूयताम् ऋषीन् षष्टिसहस्राणि ज्वलतो ब्रह्म तेजसा ऊर्जायां जग्निरे पुत्रा वसिष्ठस्य परं तप चित्रकेतुप्रधानास्ते सप्त ब्रह्मर्षयो मलाका चित्रकेतुः सुरोचिश्च विरजामित्र एव च उल्बणो वसुबृदानो धूमान् शक्त्यादयो परे चित्तिस्त्वर्थर्वणः पत्नी लेभे पुत्रं धृतव्रतं दध्यश्चमश्वशिशिरं भृगोर्वंशं निबोध मे भृगुख्यात्यां महाभाग पत्न्यां पुत्रान् जीजनत् दादारं च विधातारं श्रियं च भगवल्पराम् आयतिं नियतिं चैव सुते मेरुस्तयोरदात् ताभ्यां तयोरभावादां मृकण्ठप्राण एव च मार्कण्डेयो मृकण्डस्य प्राणाद्वेदशिरा मुनिः कविश्च भार्गवो यस्य भगवानुशनासुतः त एते मुनयक्षक्तर्लोकान् सर्गैरभावयन् एष कर्दमद्दौहित्र सन्दानः कदिदस्तव शृण्वद श्रद्ददानस्य सद्य पापकरः परः प्रसूदी मानवीं दक्ष उभये मेह्यजात्मजः तस्यां ससर्ज दुहितृः षोडशामललोचनाः त्रयोदशाधा धर्माय तदैकामग्नये विभुः पितृभ्य एकां युक्तेभ्यो भवायैकां भवच्छित्ते श्रद्धा मैत्री दया शान्ति तुष्टिपुष्टिक्रियो नदिः बुद्धिर्मेधातिदीक्षाहिर्मूर्तिर्धर्मस्य पत्नयः श्रद्धासूतः शुभं मैत्री प्रसादमभयं दया शान्तिसुखं मुदं तुष्टिः स्मयं पुष्टिरसूयता योगं क्रियो नदिर्दर्पम् अर्थं बुद्धिरसूयता मेधा स्मृतिं तितिक्षातु क्षेमं ह्रीप्रश्रयं सुतं मूर्तिः सर्वगुणोत्पत्तिर्नरनारायणा वृषि ययोर्जन्मन्नद्यो विश्वम् अभ्यन्नन्दत्सु निर्वृतं मनांसि कुकुभो वाताः प्रसेदुः सरिदोद्रयः दिव्यवाद्यन्दतूर्याणि पेदुः कुसुमवृष्टयः मुनयस्तुष्टुवुसुष्टाः जग्नुर्गन्धर्वकिन्नराः नृत्यन्ति स्म स्त्रियो देव्य आसीत् परममङ्गलम् देवा ब्रह्मादयः सर्वे उपदस्तुरभीष्टवैः
देवा ऊचुः यो मायया विरचितं निजयात्मनीदं के रूपभेदमिव तल्प्रदीक्षणज्ञाय एतेन धर्मसदने ऋषिमूर्तिनाद्य प्रादुश्चकार पुरुषाय नमस्परस्मै सोऽयं स्थितिवृद्धिकरोपशमाय सृष्टान् सत्त्वेन सुरगणाननुमेय तत्त्वकाम् दृश्याबदब्रकरुणेन विलोकनेन यच्छ्रीनिकेतममलं क्षिपतारविन्दम् एवं सुरगणैस्ताद भगवन्तावभिष्टुदौ लब्धावलोकय्य यत्तुर अच्छिदौ गन्धमामदरं ताविमौ वै भगवतो हरेरंशाभिहागतौ भारव्यमाय च भुवः कृष्णौ यदुकुरुद्वहौ स्वाहाभिमानिनश्चाग्ने आत्मजां स्त्रीनजीजनल् पावगं पवमानं च शुचिं चक्षुधभोजनं तेभ्योऽग्नयः समभवं चत्वारिंशश्च पञ्च च त एवैकपोपरश्चाशत् साकं पितृपितामहैः वैतानिके कर्मणि यन्नामभिर्ब्रह्मवादिभिः आग्नेय इष्टयो यज्ञे निरूपन्त्येज्ञयस्तु ते अग्निश्वाता बहिर्षद सौम्या पितर आजजप्याः साग्नयो नग्नयस्तेषां पत्नी दाक्षायणी स्वधां तेभ्यो ददार कन्ये द्वे वयुनां दारिणीं स्वधाम् उभे ते ब्रह्मवादिन्यौ ज्ञानविज्ञानपारगे भवस्य पत्नी तु सती भवं देवमनुव्रता आत्मनः सदृशं पुत्रं न लेभे गुणशीलतः पितर्यप्रतिरूपे स्वे भवाया नागसेरुषा अप्रौढैवात्मनात्मानम् अजहाद्योगसंयुधा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्स्कन्धे विदुरमैत्रेयसंवादे प्रथमोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द नारायण अखिल गुरो भगवन् नमस्ते।